संहारम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् त्रिसाहैर्बिल्वपत्रैश्च अच्छित्रैर्कोमलैश्चुभै तव पूजां करिष्यामि एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् सर्वत्रैलोक्यकर्तारम् सर्वत्रैलोक्यपावनम् सर्वत्रैलोक्यहर्तारम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् नागादिराजवलयम् नागहारेण भूषितम् नागकुण्डलसंयुक्तम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् त्रिलोचनं दशभुजं दुःखादेहोर्तधारिणं विभूत्यार्चितं देवम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् त्रिशूलधारिणं देवं नागाभरणसुन्दरम् चन्द्रशेखरमीशानम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् गङ्गाधरम् उमानादं पणिकुण्डलमण्डितं कालकालं गिरीशं च एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् स्फटिकसङ्कासं चितिकण्डं कृपानिधिं सर्वेश्वरं सदा शान्तम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् सच्चिदानन्दरूपं च पारनन्दमयं शिवं वागीश्वरं चिदाकाशम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् शिविविष्टं सहस्राक्षं दुत्तुभ्यां च निषङ्गिणं हिरण्यबाहुं सेनान्यम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् अरुणं वामनं दारम् वास्तव्यं चैव वास्तुवं ज्येष्ठं कनिष्ठं वैशान्तम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् हरिकेशं सनन्दीशम् उच्चैर्घोषं सनादनम् अघोररूपकं कुम्भम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् पूर्वजाभरजं याम्यं सुष्मदष्करनायकम् नीलकण्ठं जगन्यं च एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम्
एकबिल्वं नित्यार्पणम् कुमारं कुचलं पूव्यं वदान्यं च बहारदं दौर्यं च दैवं च एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् दशकर्णं ललाटाक्षं पञ्चवक्त्रं सदाशिवं अशेषपापसंहारं शम्भुम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् नीलकण्ठं जगद्वन्द्यं दीननाथं महेश्वरं महापापहरं शम्भुम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् चूडामणिकृतवेतुं वलयीकृवासुकी कैलासनिलयं भीमम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् कर्पूरकुन्दधवळं नरकार्णवतारकं करुणामृत सिन्धुं च एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् महादेवं महात्मानं भुजङ्गाधिपकङ्कणं महापापहरं देवम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् भूदेशं कण्ठपरशुं वामदेवं विनागिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् बालेक्षणं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितं खड्वाङ्गम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्गं वृषभारूढम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् एकबिल्वं नित्यार्पणम् ढमढमढमरु बजे शङ्कर गण गण गण्डा बजे भोलेनाथ शम्भो शङ्कर नित्यानन्द शम्भो शङ्करा शिव शङ्करा नित्य शङ्करा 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 शम्भो शङ्करा नित्य शङ्करा शिव शम्भो महादेवा शङ्करा नित्य शङ्करा शिव शम्भो महादेवा शङ्करा नित्य शङ्करा
शम्भो महादेवा शङ्करा नित्य शङ्करा शिव शम्भो महादेवा शङ्करा नित्य शङ्करा शम्भो शङ्करा नित्य शङ्करा शम्भो शङ्करा शिव शङ्करा नित्य शङ्करा शम्भो शङ्करा नित्य शङ्करा शम्भो शङ्करा नित्य शङ्करा शिव शम्भो महादेवा शङ्करा नित्य शङ्करा शिव शम्भो महादेवा शङ्करा नित्य शङ्करा शिव शम्भो महादेवा. Let's start today's 12-hour session. See, the today's session purpose is Turiyatita getting established in your neurological circuits. Means it has to become part of your body, not just mind. Yesterday I introduced it. Naturally, when I introduce it, can only become part of your mind. Today I am going to push it to become part of your body. Understand? Only anything becomes part of your body, it will become your reality. That is why many times Vedantis utterly fail. They miss making this higher reality part of their body. So today's goal is making it as part of your body. Understand? You can bring up any question. It does not necessarily need to be only about 25 states of consciousness. Anything which is sitting in you heavy, you can bring up. If it is too personal, then bring it up in the energy session when we have. But anything you can ask openly. Like something is not right in your house, which you can share openly. Which you can't share openly, ask in the energy session. The personal questions, whatever you can share openly, whatever you can ask openly, you can bring everything. I am going to sit and attend everything. I'll listen to everything, because only when you release whatever is sitting heavy in you, I can make this experience as part of your body. Now I have to bring it into your body, not just mind. Anything, any higher reality, higher states of consciousness, I can introduce to your mind, but that is not enough. It has to become your body. Say, I am going to bring this Turiyatita into your body, so there will be huge healing in the body. All the physical ailments will be healed today. Because today only I am going to bring that into body. प्रेम मुदित मनसे कहो नित्य नित्य नाम प्रेम मुदित मनसे कहो नित्य नित्य नाम प्रेम मुदित मनसे कहो नित्य नित्य नाम